नमः उमा महेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सती पुरन्दराभ्यां नमः माता पितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः श्री गुरुचरणकमलेभ्यो नमः विश्वेशं माधवं दण्डिं दण्डपाणिं च भैरवां वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं कुरु भानं ब्रह्मा विष्णु महेश्वराभ्यां नमः उमा महेश्वराभ्यां नमः।